नमस्सर्वेभ्यः लघुसिद्धान्तकौमुद्याः अस्मिन् वर्गे सर्वेषां स्वागतं क्षन्तव्याहं देर् वास् अ बिट् आफ् अ डिले बिकास् आफ् सम् टेक्निकल् इश्यू ऐ कुडण्ट् कनेक्ट् येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम् सर्वे हल्सन्धिप्रकरणस्य परीक्षां लिखितवन्तः इति मन्ये परीक्षायाः प्रश्नपत्राणि तत्र जालपृष्ठे तत्र स्थापितानि सन्ति सप्तमाध्यायस्य अन्ते लघुपरीक्षा इति नाम्ना तत्र उभयोः इत्युक्ते प्रातःकाले एवं सायङ्काले श्रूयते वा आर् यु एबल् टु हियर् मी Yes, there's no problem. I can hear you. Okay, so I think maybe some people have a problem. I can hear you. Sorry? I can hear you quite well. Okay, yeah. I don't know why it shows some issue. ओके सो उभयोः परीक्षयोः तत्र प्रश्नपत्राणि स्थापितानि सन्ति यदि केऽपि इच्छन्ति पुनः प्रयत्नं कर्तुमर्हन्ति तत्रैव उत्तराणि अपि दत्तानि शीघ्रं सकृत् परिशील्य अग्रे गच्छामः यदि केऽपि प्रश्नाः सन्ति परीक्षाविषये तदपि प्रष्टुमर्हन्ति तत्र आदौ संयोजनम् एतत् प्रायः सर्वैः सम्यगेव कृतं साक्षात् सूत्रस्य कार्येण सह योजनं करणीयं तत्र छेच इति तुगागमः नश्च इति धुडागमः डस्सि धुट् नश्च इति क्रमः अन्यत्र तु तत्रैव अस्ति कुक् ङ्णोः कुक् टुक् शरि इति अमुडागमः तु ममो ह्रस्वारचि अमुन्नित्यम् इत्यनेन एवमेव आदेशसन्धीनां संयोजनं स्तोश्चुनाश्चुः इति श्चुत्वं झलाञ्जशुन्ते इति जष्ट्वं षष्ठोटि इति छत्वं खरीच इति चर्त्वं भवति अत्र न कश्चित् सन्देहः इति मन्ये कस्यापि अग्रे पदान्तस्य नकारस्य लकारे परे किं कार्यं भवति इति प्रश्नः पदान्तः नकारः चेत् तत्र अग्रे छव् वर्णः अस्ति चेत् नश्चव्यप्रशान् इत्यनेन रुत्वं सम्भवति इदं लकारः छव् वर्णः नास्ति नश्च इति तुगागमार्थं तु सकारः अपेक्ष्यते डः सि धुट् नश्च सकारस्य एव धुडागमः भवति अत्र लकारः अतः तदपि न भवति नश्चापदान्तस्य इति तु अपदान्तस्य नकारस्य अतः अत्र तोर्लि इत्यनेन परसवर्णः अनुनासिकः लकारः भवति विद्वान् लिखति विद्वान् लिखति इति एतेषु कुत्र श्चुत्वसन्धिः न भवति इति प्रश्नः न भवति इत्येव तत्र सम्यक् पठनीयं प्रायः तेन कारणेन कश्चित् उत्तरं सम्यक् न दत्तं तत्र सकारस्य षकारे परे भवत्येव रामश्येते रामश्येते इति दकारस्य जकारे परे जकारादेशः तत्र बहुत्र भवति सद् जनः सज्जनः इति
जकारस्य नकारे परे अपि नकारस्य श्चुत्वं भवति राज्ञा राज्ञः इत्यादि। शकारस्य नकारे परे शात इति सूत्रेण श्चुत्व निषेधः भवति। शात परस्य तवर्गस्य श्चुत्वं न भवति। प्रश्नः विष्णः इत्यादि उदाहरणानि। एतेषु कुत्र नकारस्य ष्टुत्वं भवति इति प्रश्नः, तत्र विराड् नमति, तत्र नपदान्ताट्टोरणम् इत्यनेन ष्टुत्वं निषिध्यते। पदान्ते टवर्गः, अग्रे नकारः। कुर्वन् षष्ठम् इत्यत्र तोषि तवर्गस्य षकारे परे ष्टुत्वं निषिध्यते। महान् ठङ्कारः, अत्रैव बहूनां प्रायः सन्देहः आसीत्, अत्र किं भवति, नश्चव्यप्रशान् इत्यनेन ऋत्वं भवति। ऋत्वं तृतीयपादे अस्ति, ष्टुत्वं चतुर्थपादे, अतः ष्टुत्वम् असिद्धम्, आदौ ऋत्वमेव भवति। महार् ठङ्कारः, अग्रे अन्यानि कार्याणि भवन्ति चेत् महांष्ठङ्कारः, महाष्ठङ्कारः इति रूपद्वयं सिद्ध्यति। तत्र नकारस्य ष्टुत्वं तु नैव भवति। राड् नगरी, अत्र नपदान्ताट्टोरणम् इत्यनेन ष्टुत्वनिषेधे प्राप्ते अनां नवति नगरीणाम् इति वाच्यम् इति वार्तिकबलेन ष्टुत्वं भवति। राण्नगरी इति रूपं सिद्ध्यति। बलवान् शत्रुः, संहितायाम् एतेषु किं रूपं न साधु इति प्रश्नः, तत्र यत्र यत्र नकारः शकारः भवति तत्र कारिका स्मर्तव्या। न्यचौ, यचछा, यचशा, यशाविति चतुष्टयं रूपाणामिह इति। सो ञश, ञच, ञचछ इति रूपत्रयम् अपि साधु भवति। अत्र शत्रुः इति शकारः छव् वर्णः नास्ति, छठथ चटत, अतः नश्चव्यप्रशान् इत्यस्य प्रवृत्तिः न भवति। बलवांश्चत्रुः इति न भवति। अन्यानि त्रीणि अपि रूपाणि साधूनि भवन्ति। विसर्गस्य पकारे परे कौ आदेशौ भवतः इति प्रश्नः। कुप्पोः कः पौ च इति एकमेव सूत्रम्, तेन विसर्गस्य पकारे परे उपध्मानीयः, पक्षे विसर्गः, उभयम् अपि तेनैव सूत्रेण दीयते, अतः उपध्मानीयः विसर्गश्च इति उत्तरं सम्यक् भवति। संकृतं, संस्कृतम्, अत्र ककारात् पूर्वः सकारः कथम् उत्पद्यते इति प्रश्नः। तत्र आदौ एव संपरिभ्यां करोतौ भूषणे इत्यनेन सुडागमः, अतः संस्कृतं, समसुटि इत्यादि सन्धिः, पुनः तत्र ऋत्वं सकारः इत्यादि अनन्तरमेव भवति, अतः अयं सकारः सुडागमस्य सकारः। अन्यः अत्र संस्कृतम् इत्यस्य कथं सिद्धिः, संस्कृतम् इति स्थिते समोवालोपमेके इत्यनेन मकारस्य लोपः, पूर्वं विद्यमानस्य अनुस्वारागमः इत्यनेन संस्कृतम् इति एकसकारं रूपं सिद्ध्यति। तत्र अस्य सकारस्य उत्पत्तिः संपरिभ्यां करोतौ भूषणे इति सुडागमेन भवति। अग्रे सत्यम् उत मिथ्या इति प्रश्नः। सत्कार्यम्, अत्र झलाञ्जशोन्ते इत्यस्य सूत्रस्य प्रसक्तिः न भवति इति प्रश्नः। इदं पुनः पुनः वर्गेपि बहुवारम् उक्तं, जष्ट्वम् अनैमित्तिकं भवति, अर्थात् पदान्ते विद्यमानस्य सर्वस्यापि झल्वर्णस्य जष्ट्वं भवति। अग्रे स्वरः भवेत्, मृदुव्यञ्जनं भवेत्, कर्कशव्यञ्जनं भवेत् इत्यादि कोऽपि नियमः नास्ति, अतः यत्र कुत्रापि झल्वर्णः अस्ति चेत् तत्र जष्ट्वस्य प्रसक्तिः भवति। पुनः खरीच इत्यनेन चर्त्वे कृते सत्कार्यम् इति रूपं सिद्ध्यति, किन्तु जष्ट्वं तु तत्र भवत्येव, अतः इदं मिथ्या, प्रसक्तिः न भवति इति वाक्यं
मिथ्या। वर्गेषु हकारस्य अन्तरतमः वर्णः वर्गचतुर्थः इति सत्यमेव। संवारः, नादः, घोषः, महाप्राणः इति बाह्यप्रयत्नसाम्यं भवति। अत एव वाग्घरिः, तद्धितम् इत्यादि सर्वत्र झयोहोऽन्यतरस्याम् इत्यत्र हकारस्य वर्गचतुर्थः आदेशः भवति। टित् आगमः स्थानिनः अन्तावयवः भवति। आद्यन्तौ टकितौ इति सूत्रम्, आदिः टित् आदौ कित् अन्ते इति नियमः। अतः टित् अन्तावयवः भवति इति मिथ्या, क्षम्यताम्, मयैव अत्र दोषः कृतः। टित् अन्तावयवः भवति इति मिथ्या, कित् अन्तावयवः भवति इति अपरस्मिन् पत्रे तु तद् दत्तमासीत्। कित् आगमः अन्तावयवः भवति इति सत्यम्। सो दिस् इस् राङ्ग्, प्लीस् note that this is wrong and don't ask me again. I will change this. Tit agamaha adyavayavaha bhavati. Atah antavayavaha bhavati iti mithya bhavati. Apadantasya anusvarasya yayi pare nityam parasavarnaha bhavati iti सत्यम्। अपदान्ते परसवर्णः नित्यः, वा पदान्तस्य इत्यनेन पदान्ते एव विकल्पः। अतः अपदान्तस्य नित्यं परसवर्णः भवति इति सत्यम्। मृदुव्यञ्जने परे विसर्गस्य सम्भवः नास्ति। खर् अवसानयोर्विसर्जनीयः इति सूत्रम्। खरि परे विसर्गः भवति अथवा अवसाने विसर्गः भवति, मृदुव्यञ्जने परे तु विसर्गस्य सम्भवः नास्ति। अतः इदं सत्यम्। सूत्रस्य अर्थः एतत्तु प्रायः अत्र वक्तुं किमपि नास्ति। नष्टापदान्तस्य झलि, अपदान्तयोः नकारमकारयोः झलि परे अनुस्वारः भवति। तत्र सूत्रार्थः दत्तः, तत्तु ज्ञायेत। सर्वाणि साधुरूपाणि चिनुत संहितायाम् इति स्पष्टमस्ति। सर्वत्रापि संहिता अस्ति इति मत्वा एव साधुरूपाणां चयनं करणीयम्। वाङ्मयम् इत्यत्र मयट् इति प्रत्ययः, प्रत्यये भाषायां नित्यम् इत्यनेन नित्यम् अनुनासिकादेशः भवति। अतः वाङ्मयम् इति एकमेव रूपं साधु। सत् शास्त्रम्, तत्र सच्छास्त्रं सच्छास्त्रम् इति रूपद्वयं भवति। छत्वं विकल्पेन, अन्ये सर्वे सन्धयः नित्यं भवन्ति। पुनः वदामि, यत्र साधुरूपम् इत्युच्यते तत्र फैनल् फार्म् एव चिन्तनीयं। मध्ये किं किं भवति इत्यादि न चिन्तनीयं। तत्र मध्ये सद् शास्त्रम् इति भवति सत्यं, किन्तु तत्तु साधुरूपं नास्ति। यु केन् नाट् यूस् सद् शास्त्रम् इन् अ वाक्य, बिकास् यु केनाट् स्टाप् अट् जष्ट्व। अग्रे श्चुत्वम् अपि नित्यं भवति, खरि च इति चर्त्वम् अपि नित्यं भवति। सो द ओन्ली टू फार्म्स् विच् यु केन् यूस् इन् द लाङ्ग्वेज् आर् सच्छास्त्रम् अण्ड् सच्छास्त्रम्। साधुरूपाणि इति यदा प्रश्नः भवति तदा अन्तिमं साधुरूपम् एव चेतव्यं, मध्ये किं किं भवति इति प्रश्नः नास्ति। न एतद् मम, आदौ तत्र वृद्धिसन्धिः, ततः विकल्पेन अनुनासिकः, यरोनुनासिकेनुनासिको वा। अतः नैतद् मम, नैतन्मम इति रूपद्वयं सिद्ध्यति। सन् सः, अत्र नश्च इति धुडागमः विकल्पेन, अतः सन्ध सः, सन् सः, किन्तु धकारः न तिष्ठति। तत्र खरि च इत्यनेन तस्य चर्त्वं भवति, सन्त् सः, सन् सः। बहुभिः अत्र सन्त् सः इत्यपि शुद्धं वा इति पृष्टं, वर्गे अपि उक्तमासीत्। चर्त्वम् असिद्धं भवति। चयोद्वितीयाश्चरी पौष्करसादेः इति वार्तिकं 48 अस्ति, खरिच इति सूत्रं तु 55।
चर्त्वम् असिद्धं भवति अतएव अत्र तुगागमः न दत्तः धुडागमः दत्तः इत्यपि उक्तं तत्र द्वितीयादेशः अत्र न भवति रूपद्वयम् एव साधु प्रत्यङ् षष्ठः अभ्यासे अपि बहुवारं पुनः पुनः पृष्टम् इति मन्ये तत्र ङणोः कुक्टुक्षरि इति कुगागमः तस्य चयोद्वितीयः इति द्वितीयादेशः एवं प्रत्यङ्क् षष्ठः प्रत्यङ्क् षष्ठः प्रत्यङ् षष्ठः इति रूपत्रयं भवति अत्र मूर्धन्य षकारस्य षष्ठोटि इति छत्वं न भवति तालव्यषकारस्यैव भवति अतः प्रत्यङ्क् षष्ठः इति असाधु रूपम् कान् कान् अत्यन्तं सरलमेव कानाम्रेडिते इति रुत्वम् अनुनासिकः अनुस्वारः इति रूपद्वयं शुद्धम् उद् स्तब्धः अत्र परसवर्णः उ त थ त उत्तब्धः थकारस्य झरोझरिसवर्णे इत्यनेन लोपे तु उत्तब्धः इति रूपद्वयं साधु अन्यत् सर्वमपि असाधु भवति सन्धि छेदः अत्र छेच इत्यनेन नित्यं तुगागमः भवति सन्धिच्छेदः इत्येव शुद्धं सन्धिच्छेदः इति अशुद्धं रूपम् अत वस्तुतः समासः अस्ति संहिता अपि नित्या अतः सन्धिच्छेदः इति एकमेव रूपं साधु भवति परं ज्योतिः मोनुस्वारः इति अनुस्वारः वाक् पदान्तस्य इति विकल्पेन परसवर्णः परञ्ज्योतिः परं ज्योतिः इति रूपद्वयं शुद्धम् गतान् उवाच अत्र गतान् इत्यत्र दीर्घः गमो ह्रस्वादचि गमुन्नित्यं ह्रस्वस्वरः ततः नकारः अस्ति चेदेव गमुडागमः भवति अत्र दीर्घः अस्ति इत्यतः गतानुवाच इति न भवति गतानुवाच इत्येव पदान्ते अनुस्वारः अपि न भवति अतः वस्तुतः अत्र सन्धिकार्यं किमपि नास्ति केवलं न उ नु इति वर्णमेलनमेव भवति अग्रे प्रक्रिया दत्ता आसीत् तत्र सरलमेव तत्र प्रथमं किम् आदौ नश्चव्यप्रशान् इति ऋत्वं ततः अनुस्वारागमः अनुनासिकात् पर्वनुस्वारः इति विसर्गः खरवसानयोर्विसर्जनीयः विसर्जनीयस्य सः ततश्च स्तोश्चुनाश्चुः इति सूत्राणि प्रथमं नश्चव्यप्रशान् इति द्वितीयम् अनुनासिकात् परोनुस्वारः इति पञ्चमं स्तोश्चुनाश्चुः इत्यनेन श्चुत्वम् सत् चित् अत्र आदौ झलाञ्जशोऽन्ते इति जष्ट्वं ततः स्तोश्चुनाश्चुः इति श्चुत्वं खरि च इति चर्त्वं तदेव क्रमशः तदेव पृष्टं तत्र कदाचित् केवलं रूपं दृष्ट्वा न लेखनीयं किं सूत्रम् इत्यपि दृष्ट्वा चेतव्यम् आसीत् अत्रापि सज्ज चित् इत्यस्ति किन्तु झलाञ्जशोऽन्ते इत्यस्ति अतः सूत्रम् अपि दृष्ट्वा चेतव्यं सच्चित् इत्यत्र खरि च अन्यदपि पत्रं प्रायेण समानमासीत् यत्र यत्र भेदः तत्रैव पश्यामः पदान्तस्य मकारस्य लकारे परे किं कार्यं भवति नकारस्य तोर्लि इति परसवर्णः मकारः चेत् मोनुस्वारः इत्यनेन अनुस्वारः भवति इदं सर्वं समानम् पुं कोकिलः अत्र सकारः कथम् उत्पद्यते इति चेत् अत्र सम्पुङ्कानां सो वक्तव्यः इति विसर्गस्य सकारादेशः भवति अत्र सुडागमः नास्ति पुर् कोकिलः तत्र रेफस्य विसर्गः विसर्गस्य सम्पुङ्कानां सो वक्तव्यः इत्यनेन सकारादेशः भवति अतः तस्य सकारः
पुंस्कोकिलः इत्यत्र श्रूयते. वर्गेषु सकारस्य अन्तरतमः वर्णः वर्गचतुर्थः इत्यस्ति. इदं मिथ्या, यतः द्वितीयः विवार श्वास घोषमहाप्राण इत्यनेन वर्ग द्वितीयः एव अन्तरतमः भवति, न तु वर्गचतुर्थः. कित् आगमः अन्तावयवः भवति इति सत्यम्. पदान्तस्य अनुस्वारस्य नित्यं परसवर्णः भवति इति मिथ्या. अपदान्ते नित्यं भवति, पदान्ते तु विकल्पेन भवति. एते सर्वे प्रश्नाः समानाः. चिन्मात्रं यथा वाङ्मयम् एवं चिन्मात्रम् इत्यत्रापि मात्रप्रत्ययः, अतः नित्यम् एव अनुनासिकः भवति. षड् सन्तः, षट् सन्तः, षट् सन्तः इति रूपद्वयम्. अत्रापि चयोद्वितीयाः इत्यस्य प्रवृत्तिः न भवति. सुगणषष्ठः समानं, यथा प्राङ्षष्ठः एवं सुगणषष्ठः इत्यत्र. नृन् पाहि, अत्र दत्तानि सर्वाणि रूपाणि साधूनि एव. पञ्चरूपाणि तत्र साधूनि भवन्ति. उपधमानीयः, विसर्गः, केवलं नकारः, पुनः तत्र अनुनासिकः, अनुस्वारः इति. एवम् अत्र दत्तानि सर्वाण्यपि साधुरूपाणि एव आसन्. श्वेतच्छत्रम् अत्रापि नित्यं तुकागमः. प्राङ् उवाच, अत्रापि दीर्घात् परस्य गमुडागमः न भवति. ह्रस्वस्वरः प्रत्यङ्गुवाच इत्यत्र भवति, प्राङ्गुवाच इत्यत्र न भवति. अन्यत्तु समानमेव. केऽपि विशिष्यप्रश्नाः सन्ति वा प्रश्नपत्रे? सन्ति चेत् पृच्छन्तु. विल् यू बि शेरिङ्ग् दिस् आन्सर् शीट्? इट् इस् आल्रेडि शेर्ड्, इट् इस् देर् इन् द कोर्स् पेज्. सो chapter 7, at the end of chapter 7, laghu pariksha ityatra uttara patram api asti. Tatra ekatra laghu dosha asti, tadaham parishkaromi, kintu uttara patram atraiva labhyate. Mridu vyanjane pare visargasya sambhavah nasti iti prashne samhitayam iti na dattam. अतः भ्रमणः भ्रमः जातः इति. सत्यमेव, वस्तुतः मया विचिन्त्य एव न दत्तम्. वेनेवर् वी टाक् परे, इट् मीन्स् देर् इस् संहिता, बिकास् द अदर् आप्शन् संहिताभावे तु अवसानं भवति, वर्णानाम् अभावः. यदि संहिता नास्ति तर्हि मृदुव्यञ्जने परे इति वक्तुमेव न शक्नुमः. Because the opposite of samhita is samhita bhava, means it is avasana. You don't call it mridu vyanjane pare if it is not in samhita. So when you are telling something is para, it means that it is close. No chet, edi samhita nasti, tarhi tatra varnaha nasti iti matva avasanam ityeva chintayamaha. Tadarthameva vastutahamaya tasmin prashne adav samhitayam iti yojitam. Kintu, I specifically wanted to make that point, which is why I removed the samhitayam there. Whenever we are talking pare, we are assuming that there is samhita. Otherwise, there is no question of a letter being para. Uttamaha prashnaha. Happy that somebody has noted it. Anything else? We cannot go back to recheck our answer. You can actually, yada submit kriyate tada jhatiti email madhye bhavatam uttarapatrasya pratikritihi labhyate. It is possible that it has gone to spam. Even for myself, it usually, many times the Google Forms response goes to spam. So please check your spam folder. यदि तत्रापि न लभ्यते तर्हि मां सूचयन्तु, अहं पुनः प्रेषयिष्यामि, पुनः द्रष्टुं शक्यते भवद्भिः कुत्र दोषः कृतः इत्यादि.
प्लीज डिस्प्ले द ट्रेंड अनालिसिस ऑफ दिस टेस्ट. वस्तुतः मया इतोपि न कृतम्, अहं कृत्वा दृष्ट्वा प्रेषयिष्यामि. ऐ हेव् नाट् कम्बैन्ड् द टु स्लाट्स् येट्. So the curve, the average and the this ones, I'll let you know. So there were about 8 or 9 who got full only in the evening slot. In the morning slot, nobody got 40 on 40. But there were a lot of people with 39, 38, etc. But I will share it with you. Okay. After. Can you please apply explain where chayodvitiyaha vartika applies? Yatra chartvam nasti. When you have a prathama varna without applying chartva, like kugagama, tugagama, directly we are adding kakara or takara. So wherever there is a first letter of the varga without involving chartva, chartvam vina yatra वर्ग प्रथमः श्रूयते तत्र चयोद्वितीयाः इत्यनेन द्वितीयादेशः भवितुम् अर्हति, अन्यत्र न भवति. यत्र चर्त्वं कृत्वा प्रथमवर्णः भवति तत्र द्वितीयादेशः न भवति. अस्तु, अन्यः कश्चित् प्रश्नः उत्तरं दत्वा सम्पुङ्कानां सो वक्तव्यः applies to which sutram? We see in 3 sutras. Ganepi maya yam charcha drishta. See, avartika need not apply to the same sutra where it is seen. Katham vartikanam sthana nirnayaha asmabhihi kriyate iti chet. Bhashye yasmin sutre tad vartikam upanyastam. Tadeva tasya sutram iti nirnayaha kriyate. यदि सूत्रसङ्ख्या वार्तिकसङ्ख्या अपेक्ष्यते तर्हि तस्यैव सूत्रस्य सा सङ्ख्या सा या सङ्ख्या सा एव वार्तिकस्यापि सङ्ख्या इति अस्माभिः परिगण्यते. तद्दृष्ट्या वयं पश्यामः चेत् सम्पुङ्कानां सो वक्तव्यः इति वार्तिकं समस्सुटि इति सूत्रे भाष्ये दत्तमस्ति, अतः तदेव तस्य स्थानम्. सिद्धान्तकौमुद्यां लघुसिद्धान्तकौमुद्यां वा अन्यत्र तस्य वार्तिकस्य उपन्यासः भवितुम् अर्हति, किन्तु वार्तिकस्य ओरिजिनल् नेटिव् प्लेस् तु भाष्ये यत्र अस्ति तदेव. अतः सम्पुङ्कानां सो वक्तव्यः इति समस्सुटि इति सूत्रस्यैव वार्तिकम् इत्येव परिगण्यते इति एकः अंशः. किन्तु तत्र पुनः असिद्धत्वविषये बहु चर्चा कृता. यदा तु अपवादः इत्युच्यते तत्र असिद्धत्वस्य विषये चिन्तनीयं नास्ति. सो ऐ सो देर् वास् अ लाट् आफ़् डिस्कशन् अबौट् वाट् इस् असिद्ध टु वाट्. द मोमेण्ट् ऐ से अपवाद इट् मीन्स् दट् असिद्धत्व नो लाङ्गर् प्लेस् एनी रोल्. सो वेदर् इट् इस् बिफोर् आर् आफ्टर् डस् नाट् माटर्. सम्पुङ्कानां सो वक्तव्यः इति वार्तिकं कस्य अपवादः इति चेत् सूत्रद्वयस्य अपवादः. अग्रे वयं विसर्गसन्धौ तानि सूत्राणि पश्यामः. वा शरी इति एकं सूत्रमस्ति, कुप्वोः कः पौच इति अपरं सूत्रमस्ति. उभयोः अपवादत्वेन सम्पुङ्कानां सो वक्तव्यः इत्युच्यते. तत् सूत्रद्वयमपि विसर्जनीयस्य सः इत्यस्य अपवादः. सो वि विल् अण्डर्स्टाण्ड् द उत्सर्ग अपवाद क्लियर्लि वेन् वि फिनिश् विसर्गसन्धि. सो बिफोर् दट् वि डोण्ट् नीड् टु वरी टु मच् अबौट् इट्. But still, it is an apavada. So the moment I say it is an apavada, that the whole play of the asiddha is suspended. Being apavada, it will overrule all other considerations. So idanim adyatana paathasya arambham kurmaha.